व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशगत्प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। तस्यादित उदात्तम् अर्धह्रस्वम् इति सूत्रस्य व्याख्यानं साम्प्रतं प्रचलति। तत्र भगवान् भाष्यकारः तत्र समाहितवान् पूर्वं यत् आचार्यः सुहृद् भूत्वा अन्वाचष्टे इयम् उदात्तम् इयम् अनुदात्तम् अस्मिन् अवकाशे उदात्तम् अस्मिन् अवकाशे अनुदात्तम् एवं रूपेण समाहितम्। यस्य चर्चा ह्यस्तने संजाता। अधुना पुनः आक्षिपति भाष्यकारः यद्ययमेवं श्रूयत् किम् अन्यान्यप्येवं जातीयकानि नोपदिशति। अर्थात आचार्य सुहृद् भूत्वा यदुक्तवान् प्रायः सर्वत्र यानि सूत्राणि उदात्त विधायकानि अनुदात्त विधायकानि स्वरित विधायकानि सन्ति ते सम्यक्तया कथयन्ति। यथा निपाताः आद्युदात्ताः अथवा तत्र एकादेश उदात्तेन उदात्तः स्वरितोनुदात्तो वा एवं रूपेण तत्र अनेकानि सूत्राणि सन्ति ये तत्तत् कार्यं विदधति। तो तत्र सर्वत्र किम् अन्यान्यपि एवं जातीयकानि यत्र सर्वत्र उपदिशति अथवा नोपदिशति। तो कानि एवं भूतानि यत्र अयम् उदात्तः अयम् अनुदात्तः एवं रूपेण उपदेशः नास्ति। भाष्यकारः कथयति स्थानकरुणानुप्रदानानि। स्थान कंठताल्वाद्य स्थानानां वर्णनं यत्र वर्तते तत्र केवलं कंठादिस्थान विषये भक्ति एवं कर्ण विषय। कर्ण नाम तत्र आभ्यन्तर प्रयत्नः तस्मिन् विषयेपि तथैव वदति। यथा तत्र तत्र स्पृष्टं प्रयत्नं स्पर्शानाम् ईषत् स्पृष्टम् अन्तस्थानाम् ईषद् विवृतम् ऊष्णां स्वराणां च एवं रूपेण तथा कथनमस्ति। तत्र एतेषां कुत्र स्वरूपं स्यात् इति विषये भाष्यकारः तत्र सम्यक् प्रतिपादयति। व्याकरणं नाम इयम् उत्तरा विद्या सोऽसौ छन्दः शास्त्रेषु अभिविनीतः उपलब्ध्याधिगन्तुम् उत्सहते। भाष्यकारः पूर्वमेव उक्तवान् पुराकल्पे पूर्वं व्याकरणमधीयते स्म। पूर्वम् इत्थमासीत् पुराकाले अर्थात पतञ्जलेः अपि पूर्वं तत्र ये बटुकाः ब्रह्मचारिणः सन्ति पूर्वं व्याकरणस्य अध्ययनं कुर्वन्ति स्म। अनन्तरं वेदादीनाम् अन्येषां च तत्र वेदाङ्गानाम् अध्ययनं कुर्वन्ति स्म। अधुना किमस्ति वेदस्य अध्ययनं कुर्वन्ति छन्दसाम् अध्ययनं कुर्वन्ति एवमेव तत्र ज्योतिषशास्त्रस्य वेदांगत्वेन निरुक्तस्य
कल्पसूत्राणां समेषाम् अध्ययनं विधाय अनन्तरं व्याकरणस्य अध्ययनं कुर्वन्ति। अतएव भाष्यकार अत्र वक्ति व्याकरणानाम् इयम् उत्तरा विद्या सोऽसौ छन्दः शास्त्रेषु अभिविनीतः, अर्थात तत्र एवं तत्र छन्दः शास्त्रे प्रातिशाख्य शिक्षादिषु एतस्मिन् विषये नागेशः वक्ति छन्दः शास्त्रेषु नाम प्रातिशाख्य शिक्षादिषु तत्र प्रयत्नं विधाय उपलब्ध्य तेषाम् उपलब्धिं कृत्वा व्याकरणम् अधिगन्तुम् उत्सहते। व्याकरण विद्यां पठितुं सः व्युत्पत्त्या, उपलब्ध्या नाम व्युत्पत्त्या, व्युत्पत्तिः व्याकरणं विना न भवितुमर्हति कृत्वा व्याकरणस्य ज्ञानम् आवश्यकम् इति एवं मत्वा ते अनन्तरं व्याकरणस्य अध्ययनं कुर्वन्ति स्म। यद्येवं नार्थः अनेन, यदि एवम् अस्ति प्रातिशाख्यस्य अध्ययनं कुर्वन्ति तेन स्वरस्य ज्ञानमपि जातं, वेदाध्ययनेनापि स्वरस्य ज्ञानं सञ्जातं। स्वरिते कियान् भागः उदात्तः कियान् भागः अनुदात्तः एतस्यपि ज्ञानं प्रातिशाख्यादिज्ञानेनैव सञ्जातं। तर्हि तस्यादित उदात्तं वरदहरस्वम् इति यत् सूत्रं वर्तते तस्य का आवश्यकता? यद्यवेवं नार्थः अनेन अस्य सूत्रस्य आवश्यकता नास्ति, इदमपि उपलब्ध्या अधिगमिष्यति, अर्थात एतस्यापि व्युत्पत्त्यैव ज्ञानं भवितुमर्हति। अत्र उच्यते संज्ञाकरणं तर्हि इदं सूत्रं संज्ञां विदधाति। तत्र स्वरिते तत्र इयान् भागः उदात्तः इयान् भागः अनुदात्तः एवमेव न वक्यते, अपि तु तत्र आदितः पूर्वभागस्य एकमात्रिकस्य तत्र अर्धमात्रिकस्य भागस्य ह्रस्व विषये ह्रस्वस्वरिते एवमेव तत्र दीर्घस्वरिते एकमात्रिकस्य प्लुतस्वरिते सार्धैकमात्रिकस्य पूर्वभागस्य उदात्तत्वम् अपरस्य भागस्य अनुदात्तत्वम् इति एकः पक्षः। अपरः पक्षः तत्र अर्धमात्रा एव सर्वत्र उदात्ता भवति। ह्रस्वपि अर्धमात्रा उदात्ता, अर्धमात्रा अनुदात्ता, दीर्घे अर्धमात्रा अनुदात्ता, सार्धैकमात्रा अनुदात्ता, प्लुते अर्धमात्रा अनुदात्ता, सार्धद्वयमात्रा अनुदात्ता एवं रूपेणापि एकः पक्षः वर्तते। प्रथमः पक्षः कैयटस्य भट्टोजीदीक्षितस्य, द्वितीयः पक्षश्च तत्र नागेशभट्टस्य एवं स्थितिः वर्तते। अत्र संज्ञाकरणं तर्हि इदं सूत्रं संज्ञां विदधाति। पूर्वभागस्य तत्र उदात्तसंज्ञा भवति, उत्तरभागस्य अनुदात्तसंज्ञा भवति। तस्य स्वरितस्य आदितः अर्धं ह्रस्वम् उदात्तसंज्ञा भवति। प्रश्नः भवति संज्ञा आवश्यकता किं भवति, किं रूपेण तत्र संज्ञायाः प्रयोजनं सिद्ध्यते। तो संज्ञायाः प्रयोजनं भवति व्यावृत्तिर्व्यवहारो वा संज्ञायाः प्रयोजनम्। अयं देवदत्तः नति यज्ञदत्तः एवं रूपेण तत्र इतरव्यावर्तनं भवति। यज्ञदत्तः आगच्छ, यज्ञदत्तः पानीयम् आनयतु, एवं रूपेण तत्र व्यवहारेऽपि संज्ञायाः तत्र स्वरूपं जायते। तो किं कृतं भवति तत्र उच्यते त्रिरुदात्तप्रदेशेषु स्वरितग्रहणं न कर्तव्यं भवति। यत्र एवं भूतः प्रदेशः यत्र त्रयः वर्णाः अनुदात्ताः भवन्ति उदात्ताः भवन्ति, त्रिरुदात्तप्रदेशेषु तत्र स्वरितग्रहणस्य आवश्यकता नास्ति। कथम्? उदात्तस्वरितपरस्य सन्नन्तरः, उदात्तपरतः यः स्वरः स्वरितः स्वरः भवति सः सन्नतरः अर्थात एक श्रुति भवति। उदात्त स्वरितोर्यणः स्वरितोनुदात्तस्य, उदात्त स्वरितोः स्थाने यः यण् अनुदात्तः सः स्वरितः भवति। नोदात्त स्वरितोदय मगार्घ्य काश्यप गालवानाम्
इति सूत्रं वर्तते। एतत् सूत्रं तावत् कथयति यत् नोदात्त स्वरितोदय मगारे काश्यप गालवानम उदात्त परः स्वरित परश्च अनुदात्त स्वरितो न भवति। अर्थात विधि सूत्रम अपि वर्तते निषेध सूत्रम अपि वर्तते। तो स्वयमेव स्वरितस्य ज्ञानं स्यात्, पृथक्तया तत्र स्वरितग्रहणस्य आवश्यकता नास्ति इति प्रतीयते। तत्र संज्ञाकरण इति विषये प्रदीपकारः कथयति प्रदेशेषु च एकदेश प्रत्यायनात् समुदायः आक्षेप्य एवं रूपेण आक्षेप्यते इत्यस्य तात्पर्यं यत् सूत्रे स्थिति सामर्थ्यात् तथा उपस्तत्र तस्य आक्षेपः भवति तेनैव स्यात्। उच्यते संज्ञाकरणस्य एतत् प्रयोजनं न भवतु। संज्ञाकरणं कीदृशं भवति? संज्ञाकरणं तत्र एवं भवेत्, तत्र नाम यत् यतः कश्चन यथा किंचित लघीयः न स्यात्। कथम् इत्थम् उच्यते यत् संज्ञाकरणविहीनां यतो न लघीयः इति? उच्यते भगवता भाष्यकारेण लघ्वर्थम ही संज्ञाकरणम्। संज्ञाकरणमित्थं क्रियते यत् लघुरूपेणैव व्यवहारादीनां सिद्धि भवेन्नाम। तत्र संज्ञायाः यत् स्वरूपं वर्तते तदपि लघीयः स्यात्। लघीयश्च त्रिरुदात्त प्रदेश स्वरित ग्रहणं न पुनः संज्ञाकरणम्। तो त्रिरुदात्त प्रदेशेषु स्वरित ग्रहणं तत्र लघीयः भवति, किंतु संज्ञाकरणं लघीयः न भवति। कथं न भवति? यतो हि त्रिरुदात्त प्रदेशेषु स्वरित ग्रहणे नवाक्षराणि भवन्ति। उदात्तः, अनुदात्तः। तो उदात्त उदात्तोनुदात्त स्वरितः, उदात्तोनुदात्त स्वरितः एवं रूपेण उच्यमाने तत्र नवाक्षराणि भवन्ति। यदा तत्र संज्ञाकरणं क्रियते तदा 11 अक्षराणि भवन्ति। उदात्तः, अनुदात्तः, स्वरितः। समेषां तत्र पृथक् पृथक् स्वरूपं जायते। उदात्तः 3 अक्षराणि, अनुदात्तः 4 सन्ति, एवं स्वरितः अत्र 3 सन्ति। तत्र स्वरितश्च यत्र चकारस्यापि अनुकरणं तत्र ग्रहणं कर्तुं शक्यते। समुच्चयार्थम् एव रूपेण तत्र 11 अक्षराणि भवन्ति। यतोहि संज्ञायाः पृथक् पृथक् उच्चारणं क्रियते, किन्तु यदा एतेषां तथा विधानं ग्रहणं क्रियते तो उदात्तोनुदात्तस्वरिताः एवं रूपेण समस्तोच्चारणे सति तत्र 9 अक्षराणि भवन्ति इति वक्तुं शक्यते। अतएव एक संज्ञाकरणे एकादश स्वरितग्रहणे तावत् 9 अक्षराणि एवं कृत्वा अत्र संज्ञाकरणे गौरवं वर्तते। स्वरितग्रहणे तावत् तिरुदात्त प्रदेशेषु स्वरितग्रहणे तावत् तत्र लाघवं वर्तते कृत्वा संज्ञाकरणं तत्र न करणीयम्। अत्र केवलं त्रिरुदात्त प्रदेशेषु स्वरितग्रहणेनैव करणीयम् इत्थं भगवान् भाष्यकारः प्रतिपादयति। पुनः अत्र यः संज्ञापक्षी वर्तते एतस्मिन् विषये सः स्वकीयं तर्कम् उपस्थापयति। एवं तर्हि उभयम् अनेन क्रियते।
अन्वाख्यानम च संज्ञा च, अर्थात त्रिरुदात्त प्रदेशो स्वरित ग्रहणम अपि क्रियते अथ च संज्ञा विधानम अपि क्रियते। प्रश्नः भवति एकेन विधानेन एकस्यैव ज्ञानं स्यात् अपरस्य ज्ञानं कथं भवितुमर्हति। तत्र कथं पुनः एकेन यत्नेन उभयं लभ्यम्, अर्थात एकेनैव सूत्रेण तस्यादित उदात्तमरधरस्वम् इत्यनेन तत्र अन्वाख्यानमपि स्यात् संज्ञा विधानमपि स्यात् कथं भवितुमर्हति। भाष्यकारः कथयति लभ्यमित्याह, अर्थात प्राप्तुं शक्यते। कथं प्राप्तुं शक्यते? अन्वर्थग्रहणम्, अर्थ अन्वर्थग्रहणं क्रियते, अन्वर्थग्रहणं विज्ञास्यते। अर्थात अत्र यत् उदात्त इति संज्ञा विधानम् अनुदात्त इति संज्ञा विधानं स्वरित इति संज्ञा विधानं यत् वर्तते तत्र स्वकीयः यः शब्दार्थः तं शब्दार्थम अधिकृत्य एताः संज्ञाः विधीयन्ते। तस्य स्वरितस्य अर्धह्रस्वः उदात्त संज्ञं भवति। तस्य स्वरितस्य अर्धह्रस्वः उदात्त संज्ञं भवति। ऊर्ध्वम् आत्तम् इति चातः उदात्तम्। ऊर्ध्वम् आत्तम् इत्यस्य किं तात्पर्यम्? ताल्वादिषु ऊर्ध्वदेशे उच्चारणेन गृहीतम् इत्यर्थः। ऊर्ध्वम् आत्तम् चात उदात्तम्, एतस्य किं तात्पर्यम्? इयं पङ्क्तिः तत्र कठिना प्रतीयते, किन्तु एतस्य ऊर्ध्वम् आत्तम् इत्यस्य ताल्वादिषु स्थानेषु ऊर्ध्वदेशे उच्चारणेन गृहीतम्। आत्तम् नाम गृहीतम्, ऊर्ध्वम् नाम ताल्वादिषु ऊर्ध्वदेशे उच्चारणेन आत्तम् गृहीतम्, अतः उदात्तम्, अतएव तस्य उदात्त इति संज्ञा भवति। पुनः प्रश्नः भवति संज्ञा अस्वीकर्तॄणां विषये यदि तर्हि संज्ञाकरणम् उदात्तादेर् यद् उच्यते तत् स्वरितादेरपि स्यात्। तत्र यथा उदात्त विधानं भवति, उदात्तादेः प्रतिपादकं यत् शास्त्रम् अद्युदात्तश्च तत् स्वरितादेर् प्रतिपादकं प्राप्नोति। तर्हि कदाचित् प्रत्ययः उदात्तः स्यात्, कदाचित् स्वरितः स्यात्। एवं रूपेण विधानं भवितुमर्हति। भाष्यकारः समादधाति अन्वाख्यानम् एव तर्हितम्। वस्तुतः इदं सूत्रं संज्ञा विधानं न करोति, केवलम् अन्वाख्यानं करोति, तस्य प्रतिपादनं करोति। अत्र यतोहि यावद् उच्चैः उदात्तः इत्यादि संज्ञाकरणं तत्संज्ञाकरणं वस्तुतः मंदबुद्धि प्रतिपादनार्थं वर्तते। अतः भाष्यकारः अपि कथयति अन्वाख्यानमेव तर्हि इदं मंदबुद्धेः। कथं मंदबुद्धि कथनं वर्तते? यतोहि यः तीव्रबुद्धिः भवति स्वकीयेन उच्चारणेनैव अयम् उदात्तः अयम् अनुदात्तः अयम् स्वरितः इत्यस्य ज्ञानं परम्परया सम्यक्तया कर्तुम् अर्हति। किन्तु यः मंदबुद्धि अर्थात यः अभ्यासेनापि अयम् उदात्तः अयम् अनुदात्तः अयम् स्वरितः इत्याकारकं ज्ञानं कर्तुं समर्थः न भवति, तस्य कृते अन्वाख्यानं भवति। यस्वरितस्य आदिः उदात्तः, उदात्तः नाम ताल्वादिसभागेषु स्थानेषु यस्य ऊर्ध्वभागेन उच्चारणं भवति स उदात्तः, यस्य अधोभागेन उच्चारणं भवति स अनुदात्तः। यत्र च द्वयोः समाहरणं यस्मिन् अचि स अच् स्वरितः भवति। एवं रूपेण मंदबुद्धीनां प्रतिपादनाय तेषां ज्ञानाय अत्र एवं भूतम् अन्वाख्यानमपि करणं भवति। उच्चैः आदीयते इति उदात्तः, नीचैः अनुदीयते इति अनुदात्तः। एवं रूपेण तत्र स्वरः स्वरौ उदात्तानुदात्तौ अस्तः यस्मिन् असौ स्वरितः। एवं रूपेण तादृशं व्याख्यानं भवितुमर्हति।
अन्वाख्याने। अत्र एतस्य सूत्रस्य विषये तत्र भगवान् कात्यायनः किञ्चित् नवीनं वक्ति यत् एतस्य सूत्रस्य यः उपदेशः वर्तते अत्र सः उपदेशः तत्र एतस्मिन् स्थाने उचितः नास्ति, अन्यत्र एतस्य उपदेशः करणीयः। कथं? स्वरितस्यार्धह्रस्वोदात्तादोदात्तस्वरितस्य सन्नतरादूर्ध्वमुदात्तानुदात्तस्य स्वरितात् कार्यं स्वरितादि स्वरितात् इति सिद्ध्यर्थम् इति वार्तिकम्। किं तात्पर्यम् एतस्य? स्वरितस्य अर्धह्रस्वोदात्तात् आ उदात्त स्वरित परसन्नतरः इत्येतस्मात् सूत्रात् इदं सूत्रकाण्डम् ऊर्ध्वम् उदात्तानुदात्त स्वरितः इत्यतः कर्तव्यम्। अर्थात पूर्वं सूत्रं स्यात् तो उदात्त तत्र स्वरितस्य अर्धोदात्तात् तत्र उदात्त स्वरितस्य सन्नतरः इत्यस्मात् सूत्रात् इदं सूत्रकाण्डम् ऊर्ध्वं स्यात् उदात्ताद् अनुदात्तस्य स्वरितः। पूर्वम् इदं सूत्रं स्यात्, अनन्तरं तत्र एतत् सूत्रं स्यात्। तत्र पाठस्य या योजना वर्तते सा योजना कीदृशी भवति? पूर्वम् एतस्य ज्ञानं करणीयम्। अष्टाध्याय्याम् अत्र सूत्राणां का स्थितिः वर्तते? यतोहि पूर्वम् अष्टाध्यायी गता या सति तस्य ज्ञानं करणीयम्। अनन्तरम् अत्र भाष्यानुसारेण यत् स्वरूपम् अत्र प्रदीयते तस्य ज्ञानं करणीयम्। तत्र सूत्रविषये यत् चिन्तनमस्ति तत्र पूर्वं ज्ञास्यामः। अयं विषयः तत्र एवं रूपेण वर्तते यतोहि अत्र उदात्तानुदात्तस्य स्वरितः यत् सूत्रं वर्तते तत्सूत्रम् अष्टमाध्यायी वर्तते। अष्टमाध्यायस्य चतुर्थपादस्य तत्र षट्षष्टितमम् एतत् सूत्रं वर्तते। तत्र उदात्तानुदात्तस्वरितः अनन्तरं नोदात्तस्वरितोदय मगार काश्यप गालवानाम् इति सूत्रं वर्तते। उदात्तस्वरितस्य सन्नतरः इति यत् सूत्रं वर्तते तस्य विषये किं कथनीयम्? तावत् उच्यते। अत्र कथयामि तावत्। अत्र उदात्त स्वरित परस्य सन्नतरः एतत् सूत्रम् इत्यस्मात् सूत्रात् इदं सूत्रकाण्डम् ऊर्ध्वम् अर्थात् उदात्तानुदात्त स्वरित इति सूत्रम् अष्टमाध्यायेन भवेत्। अत्र उदात्त स्वरित परसन्नतरः इत्यस्मात् पूर्वं स्यात्। तत्र उदात्त स्वरित परस्य सन्नतरः इति सूत्रं प्रथमाध्यायस्य द्वितीयपादस्य तावत्
चत्वारिंशत्तमं सूत्रं वर्तते। अथ च उदात्तानुदात्तस्य स्वरितः यत् सूत्रं वर्तते तत्सूत्रम् अष्टमाध्यायस्य चतुर्थपादस्य षष्षष्टितमं सूत्रं वर्तते। किन्तु भाष्यकारः अत्र कथयति एतत् सूत्रम् एतस्मात् सूत्रात् पूर्वं स्यात् इति। प्रश्नः भवति किं प्रयोजनम् एतस्य सूत्रस्य अत्र कथनेन? भाष्यकारः तत्र प्रतिपादयति स्वरितादिति सिद्ध्यर्थम्, अर्थात् स्वरितपरस्य उदात्तपरस्य स्वरितपरस्य एतस्य सिद्ध्यर्थं यतो हि स्वरितस्य ज्ञानं यावन्न स्यात् तत् स्वरितपरस्य सन्नतरावति इत्यस्य ज्ञानं कथं स्यात्? तो स्वरितादिति सिद्ध्यर्थम् एतत् सूत्रम् आवश्यकम्। स्वरितात् इति सिद्धिर्यथा स्यात् स्वरितात् संहितायाम् अनुदात्तानाम् इति यथा एवं रूपेण वर्तते। तेन इमं मे गंगे यमुने सरस्वती शुतुद्री इत्यत्र एक श्रुति भवति। तदा उच्यते क्व तर्हि स्यात्, अर्थात् तत्र सन्नतरः क्व स्यात्? यः सिद्धः स्वरितः कार्यं देवदत्त यज्ञदत्तौ। अत्र कार्यम् इति वर्तते। अत्र क्री धातोः अत्र ण्यत् प्रत्ययः, ण्यत् प्रत्ययः सत्वात् अत्र कार्यम् इति यद् वर्तते तत्र यकार घटकः अकारः तित् स्वरितम् इति सूत्रेण स्वरितं भवति। तेन अत्र सिद्धः स्वरितः कार्यं देवदत्त यज्ञदत्तौ इत्यत्र कार्यम् इति यत्र स्वरितं सिद्धं वर्तते इति स्वरितम् इति सूत्रेण। एवं रूपेण अत्र स्वरितज्ञानाय एतत् आवश्यकं भवति इति तात्पर्यं वर्तते। एतस्मिन् विषये तत्र यतो हि मे शब्दः यः वर्तते अनुदात्तं श्रमपादादौ इति सूत्रेण अनुदात्तं भवति। एवं गंगे यमुने सरस्वती इति आष्टिमकस्य आमन्त्रितस्य इत्यनेन तत्र एकः श्रुतिः भवति सर्वेषु। अतः एकः श्रुतौ सत्याम् अत्र सन्नतरः इत्यस्य स्वरूपम् आयाति। तो तदर्थम् एवं रूपेण तत्र सूत्राणां क्रमः करणीयः इति कात्यायनस्य कथनं वर्तते, यस्य च व्याख्यानं भगवता भाष्यकारेण विहितम्। एतस्य प्रयोजनमपि वार्तिककारः प्रयच्छति। स्वरितोदात्तार्थं च तत्रैव कर्तव्यम्। कथं? तत्र सूत्रमस्ति न सुब्रह्मण्यायां स्वरितस्य तु उदात्तः, एतत् सूत्रं वर्तते। अर्थात सुब्रह्मण्याख्ये निगदे यज्ञ कर्मणि विभाषा छंदसी इति प्राप्ता एक श्रुति न स्यात् स्वरितस्य उदात्तश्च स्यात् इति एतत् सूत्रस्य तात्पर्यम्। अर्थात सुब्रह्मण्याख्ये निगदे यज्ञ कर्मणि जप नुक्ख सामसु विभाषा छंदसी इति सूत्रेण सूत्राभ्यां प्राप्ता या एक श्रुति स न भवति। अथ च यह स्वरितः वर्तते तस्य च स्थाने उदात्तः भवति। एवं रूपेण तत्र प्रयोगोऽपि दत्तः वर्तते। इन्द्र आगच्छ एवं रूपेण प्रयोगः वर्तते। अत्र तथा विधानं भवति। अत्र इन्द्र आगच्छ, तो अत्र आगच्छ तत्र इन्द्र आगच्छ, अत्र ओमांगोश्च इति उदात्त स्वरितयोः एक आदेशः स्वरितः भवति। सुब्रह्मण्योम इत्यत्र तो प्रयोगः वर्तते। इन्द्र आगच्छतु क्व तर्हि स्यात्? यः सिद्धः स्वरितः सुब्रह्मण्योम इन्द्र आगच्छ एवं रूपेण अत्र प्रयोगः भवति। अत्र तत्र सुब्रह्मण्य ओम इत्यत्र ओमांगोश इत्यनेन पररूप एकादेशः भवति। अत्र ओम इति यः वर्तते सः तत्र उदात्तः वर्तते।
सुब्रह्मण्य इति यः शब्दः स तित्स्वरितम् इति सूत्रेण स्वरितः भवति तस्य तत्सुब्रह्मण्य या घटकः अकारः सुब्रह्मणि साधु इति सुब्रह्मण्यम् अत्र तत्र साधु सूत्रेण यत् प्रत्ययः तेन तित्स्वरितम् इति सूत्रेण सुब्रह्मण्य अत्र अकार घटकः अकारः स्वरितः भवति ओम इति उदात्तः वर्तते निपातत्वात् उभयोः यः एकादेशः पररूपरूपः सः तत्र स्वरिते वानुदात्ते पदादि सूत्रेण स्वरितः भवति एवं सुब्रह्मण्योम इत्यत्र स्वरितः सिद्धः भवति तस्य स्वरितस्य अत्र न सुब्रह्मण्यायां स्वरितस्य तु उदात्त इति सूत्रेण अत्र उदात्तता जायते तो तस्य अत्र परिज्ञानाय अपि एतस्य प्रयोजनं वर्तते एवं एतादृशः विचारः अत्र प्रदत्तः वर्तते अपरमपि प्रयोजनम् एतस्य भाष्यकारः कथयति स्वरितोदात्ताच्च स्वरितार्थम् अर्थात् स्वरितोदात्तात् च अस्वरितार्थम् तत्रैव कर्तव्यम् अर्थात् स्वरित विधानं न भवेत् यथा इन्द्रागच्छ हरिव आगच्छ अत्र आगच्छ इत्यत्र ग घटकः यः अकारः सः तत्र स्वरितः तस्य उदात्तत्वे कृते उदात्तानुदात्त स्वरितः इति छकार घटकः अकारः अपि स्वरितः भवति एवं तत्र स्वरितोदात्त अचरितार्थं कथयति स्वरितोदात्ताच्च दात्ताच्च अस्वरितार्थं तत्र स्वरितः न भवेत् इति कृत्वा एतदपि करणम् उचितं भवति अपरं प्रयोजनं वक्ति स्वरित परसन्नतार्थं च स्वरित परसन्नतार्थं च तत्रैव कर्तव्यम् अर्थात उदात्त स्वरित परसन्नता उदात्त पर है यह स्वरित पर है यह स सन्नतरः भवति माणवक जटिलकाध्यापकान्यं एवं क्व तर्हि स्यात् यह सिद्धः स्वरितः माणवकः जटिलाभिरूपक क्व अर्थ माणवक इत्यत्र अत्र माणवक इत्यत्रापि तत्र स्वरितः भवति जटिलकाभिरूपक इत्यत्रापि स्वरितः भवति क्व इत्यत्र स्वरितः अस्ति यतोहि क्व इति अत् प्रत्यान्तः अतएव स्वरितः भवति माणवक इत्यत्रापि स्वरितत्वं वर्तते जटिलाभिरूपक इत्यत्रापि यतोहि भूय प्रत्यान्तत्वात् इनित्यादि नित्यम् इति सूत्रेण यदा आद्युदात्तः भवति अनन्तरं यः अनुनासिक उदात्तानुदात्त स्वरित इत्यनेन तत्र स्वरितः भवति इति कृत्वा तत्र स्वरितत्वं ज्ञायते अर्थात् एतस्य सर्वस्य साधनार्थम् उपरोक्ता कात्यायनेन या सूत्रक्रमः सस्वीकरणीयः इति एकः पक्षः कात्यायनेन स्थापितः किन्तु तं पक्षम् एते आचार्याः एतौ आचार्यौ कात्यायनः पतञ्जलिश्च तं पक्षं खण्डयतः भाष्यकारः कथयति न वक्तव्यम् एतादृशं प्रयोजनं नास्ति सूत्रकारेण पाणिनिना यथा क्रमः स्थापितः वर्तते सः एव क्रमः बरीयान् स एव क्रमः तत्र आश्रयणीयः कथं देव ब्रह्मणोरनुदात्त वचनं ज्ञापकं स्वरितादिति सिद्धत्वस्य देव ब्रह्मणोः अनुदात्त वचनं ज्ञापकं यत् सिद्धः इति स्वरितः तात्पर्यं किमस्ति अत्र यत् अयं विचारः आगतः वर्तते यत्
सूत्रं वर्तते देव ब्राह्मणोर अनुदात्तः, अर्थात देव शब्दस्य ब्राह्मण शब्दस्य यह स्वरितः स्वरः सः अनुदात्तः भवति। एतत् सूत्रं यत् देव ब्राह्मणोः स्वरितस्य अनुदात्तवचनं ज्ञापयति तेन सिद्धं भवति यत् अनुदात्तः स्वरितः स्वयमेव सिद्धः। यतोहि स्वरितम् उद्दिश्य अनुदात्त विधानं भवति। स्वरितश्चेत् न स्यात् तस्य स्थाने उदात्त विधानं न स्यात्। देव ब्राह्मणो रनुदात्तः इति सूत्रं देव शब्द घटकस्य ब्रह्मन् शब्द घटकस्य स्वरितस्य यत् अनुदात्तत्वं शास्ति तेन ज्ञायते सिद्धः इह स्वरितः एवं ज्ञापकं भवति। तो स्वरितस्य असिद्धत्वात् अनुदात्तस्यापि विधानं तत्र अनर्थकं स्यात् इति कृत्वा स्वरितः सिद्धः भवति। फलतः तादृशः पाठः नाचरणीयः। अत्र प्रश्नः अपि भवितुमर्हति यद् ज्ञाप्यते स्वरितोदात्तात् परस्यानुदात्तस्य स्वरितत्वं प्राप्नोति। तो स्वरितोदात्त परः यः अनुदात्तः तस्यापि स्वरितं भवति। उदात्तादनुदात्तस्य स्वरितः इस सूत्रेण तत्र स्वरित विधानं भवति। एवमेव तत्र अन्यत्रापि स्वरितस्य तत्र अनुदात्तस्यापि तत्र स्वरितस्य स्वरितोदात्तपरस्य स्वरितात्परस्य अनुदात्तात्परस्य उदात्तात्परस्य अनुदात्तस्य स्वरित विधानं भवति इति विचारः तत्र संजातः। तत्र अतः अनेनैव साधनेन स्वरितसिद्धत्वं भवति। तदर्थं ज्ञापनं कथं करणीयं स्यात्। भाष्यकारः पुनः तत्र समादधाति न ब्रूमः देव ब्रह्मणोनुदात्तवचनं ज्ञापकं सिद्धः हि स्वरितः। एतत् कथनम् अस्माकं नास्ति। यद् देव ब्राह्मणोरनुदात्तं यत् सूत्रं वर्तते तेनैव एतादृशं ज्ञापनं भवति देव ब्राह्मणोरनुदात्त इति सूत्रेण। एवं तत्र ज्ञापक कथन अतः सिद्धः स्वरितः इति कथनं यत् अस्माकं वर्तते तस्य तात्पर्यमेव नास्ति। किं तर्हि तात्पर्यं वर्तते? परम एतत् सूत्रकाण्डम् अर्थात् एतत् सूत्रं तत्र देव शब्दं ब्राह्मण शब्द देवघटकः यः अच् ब्राह्मण घटकः यः स्वरितः यः वर्तते तस्य अनुदात्तत्वं यद् विदधाति तेन ज्ञायते एतादृशं यः स्वरितः सिद्धः भवति सर्वत्र। फलतः तस्यादितमुदात्तमर्धह्रस्वम् एतस्य सूत्रस्य आवश्यकता वर्तते एव। यत्र कुत्रापि स्वरितस्वरः भवति तत्र स्वरितस्वरस्य स्थाने विषये तत्र आदिः यः सः तत्र अर्धमात्रा अर्धह्रस्वम् इत्यस्य अर्धमात्रायां रूढम् इति वक्तुं शक्यते। तेन अर्धमात्रा उदात्ता भवति। अवशिष्टा मात्रा यदा तत्र उक्तं वर्तते यत् ह्रस्वे अर्धमात्रा दीर्घे तत्र सार्धैकमात्रा प्लुते सार्धद्वयमात्रा सा अनुदात्ता भवति। ये भट्टोजीदीक्षित पक्षस्य अनुयायिनः सन्ति ते इत्थं कथयन्ति यत् एवं नास्ति, अपितु तत्र एवं विचारणीयम् अस्ति यत् यः अत्र विचारः भवति
यत् एकमात्रिकः तत्र ह्रस्व विषये तत्र अर्धमात्रा उदात्त अर्धमात्रा अनुदात्त भवति, किन्तु दीर्घ विषयेपि अत्र ह्रस्वग्रहणम् अतन्त्रमिति मत्वा दीर्घे तत्र एका मात्रा तत्र उदात्ता भवति, अपरा एक मात्रा तत्र अनुदात्ता भवति। एवमेव प्लुत विषये सार्धैक मात्रा उदात्ता सार्धैक मात्रा अनुदात्ता भवति। एतस्मिन् विषये ऋक्प्रातिशाख्येऽपि प्रतिपादितं वर्तते। अनुदात्तः परः शेषः स उदात्त श्रुतिर्न चेत् उदात्तं वोच्यते किंचित् स्वरितं वाक्षरं परम्। अत्र स्वरितस्य एतस्य तात्पर्यं वर्तते स्वरितस्य परः शेषः उत्तरभागः उदात्तः प्रोक्तव्यः। यदा परम अक्षरम उदात्तं स्वरितं वा नोच्यते तद चेत् तदा सः शेषः उदात्त श्रुतिर्भवति। एतेन उदात्तं स्वरितं परम अक्षरं भवेत् तत् अनुदात्तः शेषः फलति। एवं रूपेण तथा प्रतिपादितं वर्तते। एतस्मिन् विषयेपि भूयान् विचारः तत्र वर्तते। नागेशभट्टमते शेखरे एवमेव तत्र प्रतिपादितमस्ति नागेशभट्टेन तत्र शेखरे और प्रौढमनोरमायामपि तैः प्रतिपादितं सम्यक्तया। फलतः मतान्तरेण तत्र यतोहि तत्र प्रातिशाख्य विषयेपि ऋक्प्रातिशाख्य विषये यजुष्प्रातिशाख्य विषये प्रातिशाख्य भेदात् परंपरा भेदात् एनयोः समाधानं यथा कथंचित् कर्तुं शक्यते, किन्तु सामान्येन एतदेव तत्र स्वरूपमस्ति यत् तथा समाधानम् अत्र कर्तुं शक्यते। एवं रूपेण एतस्य सूत्रस्य व्याख्यानं सम्पद्यते। अधुना अपरं सूत्रमस्ति एकश्रुति दूरात् सम्बुद्धौ। एकश्रुति दूरात् सम्बुद्धौ इति सूत्रस्य किं तात्पर्यं तावदुच्यते। तत्र काशिकायाम् उक्तमस्ति त्रैश्वर्ये पदानां प्राप्ते दूरात् सम्बुद्धौ एकश्रुत्यं विधीयते। अर्थात त्रैश्वर्ये पदानां प्राप्ते यदा दूरात् संबोधनं भवति तत्र यानि पदानि सन्ति तेषाम् एक श्रुत्या प्रयोगं विधीयते। एकश्रुति इत्यस्य किं तात्पर्यम्? एका श्रुतिर्यस्य तत् इदम् एकश्रुति, अर्थात तद्वाक्यम् एक श्रुति भवति। अर्थात दूरात् संबोधयति येन वाक्येन तत्संबोधनम संबुद्धि इति तात्पर्य। अर्थात तत्र संबुद्धि पदेन पारिभाषिकम संबुद्धि एकवचनं संबुद्धि रूपेण न गृहीतव्यम्। अपि दूरात् संबोधयति वाक्ये ये तत्र येन वाक्येन तत्संबोधनं भवति तदेव संबुद्धि पदेन तस्य ग्रहणं जायते। स्वराणाम् उदात्तादीनाम् अभिभागः भेद तिरोधानम् एकश्रुति। अर्थात तस्मिन् वाक्ये यानि पदानि सन्ति तेषु कानिचित् पदानि आद्योदात्तानि अन्तोदात्तानि मध्योदात्तानि वा भवन्ति यथा तेषां स्वरूपं वर्तते। किन्तु यदि दूरात् संबोधने तद्वाक्यं प्रयुक्तं वर्तते तदा ये उदात्तादयः स्वराः तत्र सम्प्राप्ताः वर्तन्ते तेषाम् अविभागः भवति। अर्थात केवलम् एकश्रुति रूपेणैव तेषां प्रयोगः भवति। अतएव प्रतिपादयति स्वराणाम् उदात्तादीनाम् अविभागोनां वेदतिरोधानम्। तत्र अयम् उदात्तः अयम् अनुदात्तः अयम् स्वरितः एवं रूपेण तत्र भेदविभागः न भवति। तादृश भेदतिरोधानमेव एकश्रुतिः कथ्यते। यथा आगच्छ भो माणवक देवदत्त एतद् वाक्यं तत्र दूरात् संबोधने प्रयुक्तं वर्तते। एतस्मिन् वाक्ये
तत्र अनेन सूत्रेण एकश्रुति विधानं क्रियते इति मुख्यं तात्पर्यम् एतत् सूत्र आयाति। अतः भाष्यकारः तमेव पक्षम् उत्थापयति किमिदं पारिभाषिक्याः सम्बोधिर्ग्रहणम् एकवचन सम्बुद्धिः आहुसित अन्वर्थ ग्रहणं संबोधनं सम्बुद्धिः। अर्थात यतो हि एतस्मिन् विषये विचारणीयमस्ति यत् एकवचनं सम्बुद्धि इति पारिभाषिकं सम्बुद्धिग्रहणं वर्तते। एवमेव तत्र तावत् तत्र दूरात् संबोधने यत् प्राप्तं वर्तते तदपि अन्वर्थं संबोध्यते इति संबोधनम्। तो अत्र कस्य ग्रहणं करणीयं स्यात्? भाष्यकारः अत्र विचारयति भवतु नाम कस्यापि ग्रहणं पारिभाषिकस्य वा स्यात् अन्वर्थकस्य वा स्यात्। किमनेन? भाष्यकारः प्रतिपादयति यदि पारिभाषिक्याः सम्बोधिर्ग्रहणं देवाः ब्रह्माणः अत्र न प्राप्नोति। कथं? देवाः ब्रह्माणः अत्र बहुवचनं वर्तते, तर्हि तत्र सम्बुद्धिसंज्ञैव नास्ति, तर्हि अत्र एकश्रुति न सिद्ध्येत। अन्वर्थग्रहणं चेत् क्रियते तदा न दोषः। देवाः ब्रह्माणः इति तत्र यदा दूरात् संबोधने तस्य स्वरूपम् आयाति तदा एकश्रुति भवितुमर्हति, तत्र दोषः न भवति। यद्यपि कृत्रिमस्यैव सम्प्रत्ययः इति रीत्या पारिभाषिकस्य सम्बुद्धिशब्दस्य ग्रहणं करणीयम्, तथापि अत्र एका अपरापि परिभाषा वर्तते उभयगतिरिह भवति। अर्थात यत्र कृत्रिमस्य तत्र कृत्रिमायाः संज्ञायाः ग्रहणे प्रयोग सिद्धि भवितुमर्हति तदा तत्र कृत्रिमायाः संज्ञायाः ग्रहणम्। यत्र च अकृत्रिमायाः ग्रहणे प्रयोजनं वर्तते तत्र अकृत्रिमायाः ग्रहणम्। अत्र तु एकवचनं सम्बुद्धि इति ग्रहणे तत्र स्वरूपस्य सिद्धिर्न स्यात् इति कृत्वा अत्र अन्वर्थकस्य सम्बुद्धिशब्दस्य ग्रहणम् अत्र करणीयम्। भाष्यकारः एतस्मिन् विषये समाददाति यथा एतस्मिन् विषये आचरणीयम्। एतस्मिन् विषये अन्योपि भूयान् विचारः वर्तते, यतो हि तादृशस्य विचारस्य समयः तत्र अल्पः वर्तते इति कृत्वा अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।